वागीशाद्याः स्वमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यास्युस्तन्नमामि गजाननम्। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालाम् दधाना हस्तेनैकेन पद्मम् सितमपि च शुकम् पुस्तकम् चापरेण। भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयम् निवसतु वदने सर्वदा सुप्रसन्ना। कूजन्तम् राम रामेति मधुरम् मधुराक्षरम् आरुह्य कविता शाखाम् वन्दे वाल्मीकि कोकिलम्। वाल्मीकेर्मुनिसिंहस्य कविता वनचारिणः शृण्वन् रामकथानादम् को न याति पराम् गतिम्। यः पिबन् सततम् रामचरितामृतसागरम् अतृप्तस्तम् मुनिम् वन्दे प्राचेतसमकल्मषम्। गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम् रामायण महामाला रत्नम् वन्दे नीलात्मजम्। अञ्जनानन्दनम् वीरम् जानकी शोकनाशनम् कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलम् सलीलम् यः शोकवह्निम् जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तम् प्राञ्जलिराञ्जनेयम्। आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीय विग्रहम् पारिजाततरुमूलवासिनम् भावयामि पवमाननन्दनम्। यत्र यत्र रघुनाथ कीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् बाष्पवारि परिपूर्णलोचनम् मारुतिन्नमत राक्षसान्तकम्। मनोजवम् मारुततुल्यवेगम् जितेन्द्रियम् बुद्धिमताम् वरिष्ठम् वातात्मजम् वानरयूथमुख्यम् श्रीरामदूतम् शिरसा नमामि। यः कर्णाञ्जलि सम्पुटैरहरः सम्यक् पिबत्यादरात् वाल्मीकेर्वदनारविन्दगलितम् रामायणाख्यम् मधु। जन्म व्याधि जरा विपत्ति मरणैरत्यन्त सोपद्रवम् संसारम् स विहाय गच्छति पुमान् विष्णोः पदम् शाश्वतम्। तदुपगत समास सन्धियोगम् सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितम् मुनिप्रणीतम् दशशिरसश्च वधम् निशामयध्वम्। वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातु भुवनम् पुण्या रामायण महानदी। श्लोकसार समाकीर्णम् सर्गकल्लोलसङ्कुलम् काण्डग्राह महामीनम् वन्दे रामायणार्णवम्। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत् साक्षाद् रामायणात्मना। वैदेही सहितम् सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम्। अग्रे वाचयति प्रभञ्जनसुते तत्त्वम् मुनिभ्यः परम् व्याख्यान्तम् भरतादिभिः परिवृतम् रामम् भजे श्यामलम्। वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोर्वायुवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिम् रामम् भजे श्यामलम्। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्र यमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। शिरस्यञ्जलिमाधाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठम् रामम् सत्यपराक्रमम्। पूजिता मामिका माता दत्तम् राज्यमिदम् मम तद्ददामि पुनस्तुभ्यम् यथा त्वमददा मम। धुरमेकाकिनान्यस्तामृषभेण बलीयसा किशोरीव गुरुम् भारम् नवोढुमहमुत्सहे। वारिवेगेन महता भिन्नः सेतुरिव क्षरन् दुर्बन्धनमिदम् मन्ये राज्यच्छिद्रमसंवृतम्। गतिम् खर इवाश्वस्य हंसस्येव च वायसः नान्वेतुमुत्सहे राम तव मार्गमरिन्दम। यथा चारोपितो वृक्षो जातश्चान्तर्निवेशने महांश्च सुदुरारोहो महास्कन्धप्रशाखवान्। शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थम् यस्य हेतोः सरोप्यते। एषोपमा महाबाहो त्वमर्थम् वेत्तुमर्हसि यद्यस्मान् मनुजेन्द्रत्वम् भक्तान् भृत्यान्न शाधिः। जगदद्याभिषिक्तम् त्वामनुपश्यतु सर्वतः प्रतपन्तमिवादित्यम् मध्याह्ने दीप्ततेजसम् तूर्यसङ्घात निर्घोषैः काञ्ची नूपुर निःस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव। यावदावर्तते चक्रम् यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय। भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः तथेति प्रतिजग्राह निशसादासने शुभे। ततः शत्रुघ्नवचनान् निपुणाश्मश्रुवर्धकाः सुखहस्ताः सुशीघ्राश्च राघवम् पर्युपासत। पूर्वम् तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे। विशोधित जटस्नातश्चित्रमाल्यानुलेपनः महार्हवसनो रामः तस्थौ तत्र श्रिया ज्वलन्। प्रतिकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवान् इक्ष्वाकुकुलवर्धनः। प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः आत्मनैव तदा चक्रुर्मनस्विन्यो मनोहरम्। ततो वानरपत्नीनाम् सर्वासामेव शोभनम् चकार यत्नात् कौसल्या प्रहृष्टा पुत्रलालसा। ततः शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः योजयित्वाभिचक्राम रथम् सर्वाङ्गशोभनम्। अर्कमण्डल सङ्काशम् दिव्यम् दृष्ट्वा रथोत्तमम् आरुरोह महाबाहुः रामः सत्यपराक्रमः। सुग्रीवो हनुमांश्चैव महेन्द्र सदृशद्युति स्नातौ दिव्यनिभैर्वस्त्रैर्जग्मतुः शुभकुण्डलौ। वराभरण सम्पन्ना ययुस्ताः शुभकुण्डलाः सुग्रीवपत्न्यः सीता च द्रष्टुम् नगरमुत्सुकाः। अयोध्यायाम् तु सचिवा राज्ञो दशरथस्य ये पुरोहितम् पुरस्कृत्य मन्त्रयामासुरर्थवत्। अशोको विजयश्चैव सुमन्त्रश्चैव सङ्गताः मन्त्रयन् रामवृद्ध्यर्थम् वृद्ध्यर्थम् नगरस्य च। सर्वमेवाभिषेकार्थम् जयार्हस्य महात्मनः कर्तुमर्हसि रामस्य यद्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितम् नगरान्निर्ययुस्तूर्णम् रामदर्शनबुद्धयः। हरियुक्तम् सहस्राक्षो रथमिन्द्र इवानघः प्रययौ रथमास्थाय रामो नगरमुत्तमम्। जग्राह भरतो रश्मीन् शत्रुघ्नश्छत्रमाददे लक्ष्मणो व्यजनन्तस्य मूर्ध्नि सम्पर्यवीजयत्। श्वेतम् च वालव्यजनम् जग्राह पुरतस्थितः अपरम् चन्द्रसङ्काशम् राक्षसेन्द्रो विभीषणः। ऋषिसङ्घैस्तदाकाशे देवैश्च समरुद्गणैः स्तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः। ततः शत्रुञ्जयन्नाम कुञ्जरम् पर्वतोपमम् आरुरोह महातेजाः सुग्रीवः प्लवगर्षभः। नवनागसहस्राणि ययुरास्थाय वानराः मानुषम् विग्रहम् कृत्वा सर्वाभरणभूषिताः। शङ्खशब्दप्रणादैश्च दुन्दुभीनाम् च निःस्वनैः प्रययौ पुरुषव्याघ्रस्ताम् पुरीम् हर्म्यमालिनीम्। ददृशुस्ते समायान्तम् राघवम् सपुरःसरम् विराजमानम् वपुषा रथेनातिरथम् तदा। ते वर्धयित्वा काकुत्स्थम् रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानम् भ्रातृभिः परिवारितम्। अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिभिर्वृतः श्रिया विरुरुचे रामः नक्षत्रैरिव चन्द्रमाः। स पुरोगामिभिस्तूर्यैस्तालस्वस्तिकपाणिभिः प्रव्याहरद्भिर्मुदितैर्मङ्गलानि ययौ वृतः। अक्षतम् जातरूपम् च गावः कन्यास्तथा द्विजाः नरा मोदकहस्ताश्च रामस्य पुरतो ययुः। सख्यम् च रामः सुग्रीवे प्रभावम् चानिलात्मजे। वानराणाम् च तत्कर्म राक्षसानाम् च तद्बलम्। विभीषणस्य संयोगमाचचक्षे च मन्त्रिणाम्। श्रुत्वा तु विस्मयम् जग्मुरयोध्यापुरवासिनः। द्युतिमानेतदाख्याय रामो वानरसंवृतः। हृष्टपुष्टजनाकीर्णाम् अयोध्याम् प्रविवेशः। ततो ह्यभ्युच्छ्रयन् पौराः पताकास्ते गृहे गृहे। ऐक्ष्वाकाध्युषितम् रम्यम् आससाद पितुर्गृहम्। अथाब्रवीद् राजपुत्रो भरतम् धर्मिणाम् वरम्। अर्थोपहितया वाचा मधुरम् रघुनन्दनः। पितुर्भवनमासाद्य प्रविश्य च महात्मनः। कौसल्याम् च सुमित्राम् च कैकेयीमभिवाद्य च। यच्च मद्भवनम् श्रेष्ठम् साशोकवनिकम् महत्। मुक्ता वैडूर्यसङ्कीर्णम् सुग्रीवाय निवेदय। तस्य तद्वचनम् श्रुत्वा भरतः सत्यविक्रमः। पाणौ गृहीत्वा सुग्रीवम् प्रविवेशतमालयम्। ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशुः क्षिप्रम् शत्रुघ्नेन प्रचोदिताः। उवाच च महातेजाः सुग्रीवम् राघवानुजः। अभिषेकाय रामस्य दूतानाज्ञापय प्रभो। सौवर्णान् वानरेन्द्राणाम् चतुर्णाम् चतुरो घटान्। ददौ क्षिप्रम् स सुग्रीवः सर्वरत्नविभूषितान्। यथा प्रत्यूषसमये चतुर्णाम् सागराम्भसाम् पूर्णैर्घटैः प्रतीक्षध्वम् तथा कुरुत वानराः। एवमुक्ता महात्मानो वानरा वारणोपमाः। उत्पेतुर्गगनम् शीघ्रम् गरुडानिलशीघ्रगाः। जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः। ऋषभश्चैव कलशान् जलपूर्णानथानयन्। नदीशतानाम् पञ्चानाम् जलम् कुम्भेषु चाहरन्। पूर्वात् समुद्रात् कलशम् जलपूर्णमथानयत्। सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितम्। ऋषभो दक्षिणात्तूर्णम् समुद्राज्जलमाहरत्। रक्तचन्दनशाखाभिः संवृतम् काञ्चनम् घटम्। गवयः पश्चिमात्तोयमाजहारमहार्णवात्। रत्नकुम्भेन महता शीतम् मारुतविक्रमः। उत्तराच्च जलम् शीघ्रम् गरुडानिलविक्रमः। आजहार स धर्मात्मा नलः सर्वगुणान्वितः। ततस्तैर्वानरश्रेष्ठैरानीतम् प्रेक्ष्य तज्जलम्। अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह। पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्च न्यवेदयत्। ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामम् रत्नमये पीठे सहसीतम् न्यवेशयत्। वसिष्ठो वामदेवश्च जाबालिरथ काश्यपः। कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा। अभ्यषिञ्चन्नरव्याघ्रम् प्रसन्नेन सुगन्धिना। सलिलेन सहस्राक्षम् वसवो वासवं यथा। ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामम् रत्नमये पीठे सहसीतम् न्यवेशयत्। वसिष्ठो वामदेवश्च जाबालिरथ काश्यपः। कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा। अभ्यषिञ्चन्नरव्याघ्रम् प्रसन्नेन सुगन्धिना। सलिलेन सहस्राक्षम् वसवो वासवं यथा। ऋत्विग्भिर्ब्राह्मणैः पूर्वम् कन्याभिर्मन्त्रिभिः सह तथा। योधैश्चैवाभ्यषिञ्चंस्ते सम्प्रहृष्टाः सनैगमैः। सर्वौषधिरसैर्दिव्यैर्दैवतैर्नभसि स्थितैः। चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः। ब्रह्मणा निर्मितम् पूर्वम् किरीटम् रत्नशोभितम्। अभिषिक्तः पुरायेन मनुस्तम् दीप्ततेजसम्। तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः। सभायाम् हेमक्लुप्तायाम् शोभितायाम् महाजनैः। रत्नैर्नानाविधैश्चैव चित्रितायाम् सुशोभनैः। नानारत्नमये पीठे कल्पयित्वा यथाविधि। किरीटेन ततः पश्चाद्वसिष्ठेन महात्मना। ऋत्विग्भिर्भूषणैश्चैव समयोक्ष्यत राघवः। छत्रम् तु तस्य जग्राह शत्रुघ्नः पाण्डरम् शुभम्। श्वेतम् च वालव्यजनम् सुग्रीवो वानरेश्वरः। अपरम् चन्द्रसङ्काशम् राक्षसेन्द्रो विभीषणः। मालाम् ज्वलन्तीम् वपुषा काञ्चनीम् शतपुष्कराम्। राघवाय ददौ वायुः वासवेन प्रचोदितः। सर्वरत्नसमायुक्तम् मणिरत्नविभूषितम् मुक्ताहारम् नरेन्द्राय ददौ शक्रप्रचोदितः। प्रजगुर्देवगन्धर्वाः ननृतुश्चाप्सरोगणाः। अभिषेके तदर्हस्य तदा रामस्य धीमतः। भूमिः सस्यवती चैव फलवन्तश्च पादपाः। गन्धवन्ति च पुष्पाणि बभूवो राघवोत्सवे। सहस्रशतमश्वानाम् धेनूनाम् च गवाम् तथा ददौ शतम् वृषान् पूर्वम् द्विजेभ्यो मनुजर्षभः। 30 कोटीर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः। नानाभरणवस्त्राणि महार्हाणि च राघवः। अर्करश्मिप्रतीकाशाम् काञ्चनीम् मणिविग्रहाम् सुग्रीवाय स्रजम् दिव्याम् प्रायच्छन्मनुजर्षभः। वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमानङ्गदायाङ्गदे ददौ। मणिप्रवरजुष्टम् च मुक्ताहारमनुत्तमम् सीतायै प्रददौ रामः चन्द्ररश्मिसमप्रभम्। अरजे वाससी दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे। अवमुच्यात्मनः कण्ठाद्धारम् जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारम् च मुहुर्मुहुः। तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजाम्। प्रदेहि सुभगेहारम् यस्य तुष्टासि भामिनी। तेजो धृतिर्यशो दाक्ष्यम् सामर्थ्यम् विनयो नयः। पौरुषम् विक्रमो बुद्धिर्यस्मिन्नेतानि नित्यदा। ददौ सा वायुपुत्राय तम् हारमसि ते क्षणा। हनुमांस्तेन हारेण शुशुभे वानरर्षभः। चन्द्रांशु च यगौरेण श्वेताभ्रेण यथाचलः। ततो द्विविधमैन्दाभ्याम् नीलाय च परन्तपः। सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः। सर्वे वानरवृद्धाश्च ये चान्ये वानरेश्वराः। वासोभिर्भूषणैश्चैव यथार्हम् प्रतिपूजिताः। विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्तथा सर्वे वानरमुख्याश्च रामेणाक्लिष्टकर्मणा। यथार्हम् पूजिताः सर्वैः कामैरत्नैश्च पुष्कलैः। प्रहृष्टमनसः सर्वे जग्मुरेव यथागतम्। नत्वा सर्वे महात्मानम् तदस्ते प्लवगर्षभाः। विसृष्टाः पार्थिवेन्द्रेण किष्किन्धामभ्युपागमन्। सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनम् पूजितश्चैव रामेण किष्किन्धाम् प्राविशत्पुरीम्। विभीषणोऽपि धर्मात्मा सहतैर्नैरृतर्षभैः लब्ध्वा कुलधनम् राजा लङ्काम् प्रायान्महायशाः। स राज्यमखिलम् शासन्निहतारिर्महायशाः। राघवः परमोदारो रराज परया मुदा। उवाच लक्ष्मणम् रामो धर्मज्ञम् धर्मवत्सलः। आतिष्ठ धर्मज्ञ मया सहेमाम् गाम् पूर्वराजाध्युषिताम् बलेन। तुल्यम् मया त्वम् पितृभिर्धृताय ताम् यौवराज्ये धुरमुद्वहस्व। सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरुपैति योगम्। नियुज्यमानोऽपि च यौवराज्ये ततोऽभ्यषिञ्चद्भरतम् महात्मा। पौण्डरीकाश्वमेधाभ्याम् वाजपेयेन चासकृत् अन्यैश्च विविधैर्यज्ञैः अयजत् पार्थिवर्षभः। राज्यम् 10 सहस्राणि प्राप्य वर्षाणि राघवः। शताश्वमेधानाजह्रे सदश्वान् भूरि दक्षिणान्। आजानुलम्ब बाहुः सह महास्कन्धः प्रतापवान्। लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत्। राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम्। ईजे बहुविधैर्यज्ञैः ससुहृज्ञातिबान्धवः। न पर्यदेवन् विधवाः न च व्यालकृतम् भयम् न व्याधिजम् भयम् वापि रामे राज्यम् प्रशासति। निर्दस्युरभवल्लोको नानर्थः कञ्चिदस्पृशत् न च स्म वृद्धा बालानाम् प्रेतकार्याणि कुर्वते। सर्वम् मुदितमेवासीत् सर्वो धर्मपरोऽभवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम्। आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यम् प्रशासति। रामो रामो राम इति प्रजानामभवन् कथाः रामभूतम् जगदभूद् रामे राज्यम् प्रशासति। नित्यपुष्पा नित्यफलास्तरवस्कन्धविस्तृताः काले वर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः। ब्राह्मणाः क्षत्रिया वैश्या शूद्रा लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टा स्वैरेव कर्मभिः। आसन् प्रजा धर्मरता रामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः। दशवर्षसहस्राणि दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत्। धन्यं यशस्यमायुष्यम् राज्ञाम् च विजयावहम् आदिकाव्यमिदम् त्वार्षम् पुरा वाल्मीकिना कृतम्। यः पठेत् शृणुयाल्लोके नरः पापाद्विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च। लभते मनुजो लोके श्रुत्वा रामाभिषेचनम् महीम् विजयते राजा रिपूंश्चाप्यधितिष्ठति। राघवेण यथा माता सुमित्रा लक्ष्मणेन च भरतेन च कैकेयी जीवपुत्रास्तथा स्त्रियः। भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदम् दीर्घमायुश्च विन्दति। रामस्य विजयम् चैव सर्वमक्लिष्टकर्मणः शृणोति य इदम् काव्यमार्षम् वाल्मीकिना कृतम्। श्रद्दधानो जितक्रोधो दुर्गाण्यतितरत्यसौ समागमम् च प्रवासान्ते लभते चापि बान्धवैः। प्रार्थितांश्च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वताम्। विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेत महीम् राजा प्रवासी स्वस्तिमान् व्रजेत्। स्त्रियो रजस्वलाः श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयंश्च पठंश्चेममितिहासम् पुरातनम्। सर्वपापैः प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य शिरसा नित्यम् श्रोतव्यम् क्षत्रियैर्द्विजात्। ऐश्वर्यम् पुत्रलाभश्च भविष्यति न संशयः रामायणमिदम् कृत्स्नम् शृण्वतः पठतः सदा। प्रीयते सततम् रामः स हि विष्णुः सनातनः आदिदेवो महाबाहुः हरिर्नारायणः प्रभुः। साक्षाद् रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते। कुटुम्बवृद्धिम् धनधान्यवृद्धिम् स्त्रियश्च मुख्याः सुखमुत्तमम् च श्रुत्वा शुभम् काव्यमिदम् महार्थम् प्राप्नोति सर्वाम् भुवि चार्थसिद्धिम्। आयुष्यमारोग्यकरम् यशस्यम् सौभ्रातृकम् बुद्धिकरम् शुभम् च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानमोजस्करमृद्धिकामैः। एवमेतत् पुरावृत्तमाख्यानम् भद्रमस्तु वः प्रव्याहरत विस्रब्धम् बलम् विष्णोः प्रवर्धताम्। देवाश्च सर्वे तुष्यन्ति ग्रहणात् श्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा। भक्त्या रामस्य ये चेमाम् संहितामृषिणा कृताम् लेखयन्तीह च नराः तेषाम् वासस्त्रिविष्टपे। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् युद्धकाण्डे श्रीराम पट्टाभिषेको नाम 31.1 सर्गः। प्राप्तराज्यस्य रामस्य राक्षसानाम् वधे कृते आजग्मुर्मुनयः सर्वे राघवम् प्रतिनन्दितुम्। स्वस्ति प्रजाभ्यः परिपालयन्ताम् न्याय्येन मार्गेण महीम् महिषाः। गोब्राह्मणेभ्यः शुभमस्तु नित्यम् लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयम् क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः। अधनाः सधनाः सन्तु जीवन्तु शरदाम् शतम्। चरितम् रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरम् प्रोक्तम् महापातकनाशनम्। शृण्वन् रामायणम् भक्त्या यः पादम् पदमेव वा स याति ब्रह्मणस्थानम् ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। यन्मङ्गलम् सहस्राक्षे सर्वदेव नमस्कृते वृत्रनाशे समभवत् तत्ते भवतु मङ्गलम्। मङ्गलम् कोसलेन्द्राय महनीय गुणात्मने चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम्। यन्मङ्गलम् सुपर्णस्य विनता कल्पयत्पुरा अमृतम् प्रार्थयानस्य तत्ते भवतु मङ्गलम्। अमृतोत्पादने दैत्यान् घ्नतो वज्रधरस्य यत् अदितिर्मङ्गलम् प्रादात् तत्ते भवतु मङ्गलम्। त्रीन् विक्रमान् प्रक्रमतो विष्णोरमित तेजसः यदासीन्मङ्गलम् राम तत्ते भवतु मङ्गलम्। ऋतवः सागराद्वीपा वेदा लोकादिशश्च ते मङ्गलानि महाबाहो दिशन्तु तव सर्वदा। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणायेति समर्पयामि।